गीता सुगीता कर्तव्या किमन्यैः शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखपद्माद् विनिसृता। नमो नमः प्रिय छात्राः। अद्य वयम् अष्टमकक्षायाः दीपकम् इत्यस्य पाठ्यपुस्तकस्य पञ्चमं पाठं गीता सुगीता कर्तव्या पठिष्यामः। प्रिय छात्राः, भवन्तः जानन्ति यत् कुरुक्षेत्रे प्रतिवर्षं गीता जयन्ती इति उत्सवस्य आयोजनं भवति। अस्य उत्सवस्य आयोजनं किमर्थं भवति इति भवन्तः जानन्ति वा? अस्य उत्सवस्य आयोजनम् अत्र एतदर्थं भवति यतो हि भगवता श्रीकृष्णेन गीतायाः उपदेशः अत्रैव प्रदत्तः। अस्माकं जीवने गीतायाः का उपयोगिता वर्तते अद्य वयं पठिष्यामः। कुरुक्षेत्रे श्रीगीता जयन्ती महोत्सवः भवति। महोत्सवे बहवः जनाः गतवन्तः। एकः बालकः रमेशः स्वपितुः साकं तत्र गच्छति। तत्र कथावाचकः गीतायाः वर्णनं करोति। सुमधुरा गीता अस्माभिः सुष्ठुतया गीता कर्तव्या। अन्यशास्त्रविस्तरैः अन्येषां शास्त्राणाम् अध्ययनेन को लाभः? अर्थात् अन्येषां शास्त्राणां ज्ञानम् अत्रैव निबद्धम् अस्ति। यतो हि एषा गीता स्वयं पद्मनाभस्य भगवतः विष्णोः मुखपद्मतः विनिसृता। रमेशः पितरं पृच्छति, हे पिता, गीता का? कथं च सम्यक्तया सुगीता कर्तव्या? पिता, पुत्र, द्वापरयुगस्य अन्तिमे चरणे कुरुक्षेत्रे कौरवानां पाण्डवानां च मध्ये सङ्ग्रामः अभवत्। तस्मिन् युद्धे मोहग्रस्तः अर्जुनः युद्धं कर्तुं नेच्छति। तदा भगवान् श्रीकृष्णः युद्धपराङ्मुखम् अर्जुनं कर्तव्यबोधं कारयति। श्रीकृष्णस्य ते उपदेशाः एव श्रीमद्भगवद्गीता इति कथ्यते। गीतायां कर्मयोगस्य, ज्ञानयोगस्य, भक्तियोगस्य च अमृततुल्याः उपदेशाः सन्ति। रमेशः, तर्हि सुगीता इत्यस्य कः आशयः? पिता, अस्य भावः अस्ति यत् गीतायाः अभ्यासः सम्यग् रूपेण कर्तव्यः। कार्यक्षेत्रे, जीवनक्षेत्रे च गीतायाः उपदेशः परिपालनीयः। आगच्छतु, अधुना वयं श्रीमद्भगवद्गीतायाः कांश्चन श्लोकान् पठामः। दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितिधीर्मुनि उच्यते। अन्वयः: दुःखेषु अनुद्विग्नमनाः सुखेषु विगतस्पृहः वीत राग भय क्रोधः मुनिः स्थितिधीः इति उच्यते। भावार्थः: यः मनुष्यः आपत्कालेषु उद्वेगं न अनुभवति, यः सुखप्राप्तये अपि निस्पृहः इच्छारहितः भवति, यः इच्छा, आसक्तिः, भयः, क्रोधः इत्येतेभ्यः मुक्तः भवति, सः मौनी पुरुषः स्थितप्रज्ञः भवति। क्रोधात् भवति सम्मोहः, सम्मोहात् स्मृतिविभ्रमः, स्मृतिभ्रंशात् बुद्धिनाशो, बुद्धिनाशात् प्रणश्यति। अन्वयः: क्रोधात् सम्मोहः भवति, सम्मोहात् स्मृतिविभ्रमः भवति, स्मृतिभ्रंशात् बुद्धिनाशः भवति, बुद्धिनाशात् जनः प्रणश्यति। भावार्थः: मानवस्य यदा क्रोधः भवति तदा क्रोधात् अविवेकः उत्पद्यते। अविवेकात् आत्मानं विस्मरति। किं योग्यं किंच अयोग्यम् इति अविचिन्त्य क्रोधात् व्यामोहं प्राप्नोति। यदा अधिकः व्यामोहः भवति तदा मनुष्यस्य स्मृतिः निष्क्रिया नष्टा च भवति। स्मृतेः नाशात् बुद्धिः नश्यति, बुद्धेः नाशात् सः मनुष्यः विनाशं प्राप्नोति। तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं
ज्ञानिनस्तत्त्वदर्शिनः। अन्वयः तत्प्रणिपातेन सेवया परिप्रश्नेन विद्धि। ते तत्त्वदर्शिनः ज्ञानिनः ज्ञानम् उपदेक्ष्यन्ति। भावार्थः भगवान् श्रीकृष्णः अर्जुनम् उपदिशति, हे अर्जुन, भवान् गुरोः समीपं गत्वा यथार्थ ज्ञानं प्राप्तुं प्रयासं करोतु। भवान् विनीतः जिज्ञासुः च भूत्वा गुरोः सेवां करोतु। तत्त्वज्ञानी गुरुः भवते ज्ञानं प्रदास्यति, यतः ये सत्यस्य दर्शनं कृतवन्तः ते एव यथार्थ ज्ञानिनः भवन्ति। श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः। ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति। अन्वयः संयतेन्द्रियः तत्परः श्रद्धावान् मनुष्यः ज्ञानं लभते, तथा ज्ञानं लब्ध्वा सः अचिरेण परां शान्तिम् अधिगच्छति। भावार्थः यः श्रद्धालुः मनुष्यः दिव्य ज्ञानं प्राप्तुं निरन्तरं प्रयासं करोति, तथा च यः मनुष्यः इन्द्रियाणि स्ववशे करोति, सः मनुष्यः दिव्य ज्ञानं प्राप्स्यति। तादृशं दिव्यं ज्ञानं प्राप्य सः पुरुषः जीवने अनन्तम् आनन्दं प्राप्नोति। अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च। निर्ममो निरहङ्कारः समदुःखसुखक्षमी। अन्वयः यः सर्वभूतानाम् अद्वेष्टा मैत्रः च करुणः एव निर्ममः निरहङ्कारः समदुःखसुखः क्षमी अस्ति, स एव मम प्रियः भवति। भावार्थः हे अर्जुन, यः कस्यामपि परिस्थितौ विचलितः न भवति, यः ईर्ष्यारहितः समस्त प्राणिनां कृते मित्रभावयुक्तः दयालुः च भवति, यः ममत्वरहितः अहङ्कारविहीनः सुखदुःखेषु समभावयुतः क्षमाशीलः च भवति, तादृशः पुरुषः भगवतः अत्यन्तं प्रियः भक्तः भवति। सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः। मय्यर्पितमनो बुद्धिर्यो मद्भक्तः स मे प्रियः। अन्वयः यः योगी सततं सन्तुष्टः यतात्मा दृढनिश्चयः मयि च अर्पितमनो बुद्धिः भवति, सः मद्भक्तः मे प्रियः भवति। भावार्थः हे पार्थ, यः निरन्तरं सन्तुष्टः भवति, अर्थात कस्यापि वस्तुनः अभावात् कदापि असन्तुष्टः न भवति, यः मनः इन्द्रियाणि च विजित्य संयमी भवति, यः स्वबुद्ध्या परमेश्वरस्य स्वरूपं स्थिरीकरोति, यश्च मनः बुद्धिं च ईश्वरे समर्पयति, सः मनुष्यः मम अतीव प्रियतमः भक्तः भवति। यस्मान्नो द्विजते लोकः लोकान्नो द्विजते च यः। हर्षामर्षभयोद्वेगैर्मुक्तो यः स च मे प्रियः। अन्वयः यस्मात् लोकः न उद्विजते, यः च लोकात् न उद्विजते, यः हर्ष अमर्ष भय उद्वेगैः मुक्तः स मे प्रियः भवति। भावार्थः हे अर्जुन, यस्मात् मनुष्यात् कोऽपि मनुष्यः प्राणी वा उद्विग्नः न भवति, यश्च मनुष्यः अन्यस्मात् जनात् प्राणिनः वा उद्विग्नः न भवति, यश्च हर्षेण ईर्ष्यया भीत्या चिन्तया च रहितः भवति, सः मम अतीव प्रियः भक्तः भवति। अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत्। स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते। अन्वयः यत् वाक्यम् अनुद्वेगकरं सत्यं प्रियहितं च तथा स्वाध्यायाभ्यसनं च एव वाङ्मयं तपः उच्यते। भावार्थः यत् अनुद्वेगकरं भाषणम् उद्वेगं न जनयेत्, सत्यं प्रियकरं हितकरं च भाषणं स्यात्,
तत्वाक्यं तपः इति कथ्यते। शास्त्रादीनां स्वाध्यायः तेषाम् अभ्यासः च वाचिकं तपः कथ्यते। तथा स्वाध्यायः अभ्यासश्चापि यथाविधि वाक्यं तपः इति उच्यते। अतः विद्यार्थिभिः स्मरणीयं यत् प्रियवाक्यप्रदानेन सर्वे तुष्यन्ति जन्तवः, तस्मात् तदेव वक्तव्यं वचने का दरिद्रता। इत्येव उक्त्वाहम् अधुना इतोपि विस्तरात् विरमामि। शुभास्तु सर्वेषामपि भवतां। नमो नमः, धन्यवादाः। जयतात् भारतदेशः, जयतात् संस्कृतवाणी।